सुखिना सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवा वशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावा करोमि अद्य सकलं परस्मै नारायणाय इति समर्पयामि। आँख खोलो। सच्चिदानंद भगवान की, सच्चिदानंद भगवान की, काशी विश्वनाथ भगवान की, आदि गुरु श्री शंकराचार्य भगवान की, सद्गुरु श्री स्वामी शिवानंद जी महाराज की, सद्गुरु स्वामी चिदानंद जी महाराज की, घासीदास बाबा की, गंगा मैया की, गायत्री माता की, गौ माता की, भारत माता की, सत्य सनातन धर्म की। ओम नमः पार्वते पते पतये हर हर महादेव। परम सुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादि लक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरु तं नमामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अज्ञान तिमिरान्धस्य ज्ञानाञ्जन शलाकया चक्षुरुं मीलितं येन तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। ध्यानमूलं गुरुरमूर्ति पूजामूलं गुरुरपदं मन्त्रमूलं गुरुरवाक्यं मोक्षमूलं गुरुरकृपा। और कौन सा है?